श्री पादुका सहस्रम शृङ्गार पद्धतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। शौरे शृङ्गारचेष्टानां शौरे शृङ्गारचेष्टानां शौरे शृङ्गारचेष्टानां प्रसूतिं पादुकां भजे प्रसूतिं पादुकां भजे प्रसूतिं पादुकां भजे। यामेष भुङ्क्ते शुद्धान्तात् यामेष भुङ्क्ते शुद्धान्तात् यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः पूर्वं पश्चादपि प्रभुः पूर्वं पश्चादपि प्रभुः। प्रणत त्रिदशेन्द्र प्रणत त्रिदशेन्द्र प्रणत त्रिदशेन्द्र मौलिमाला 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 मकरन्दार्द्र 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 पराग पङ्किलेन परागपङ्किलेन परागपङ्किलेन अनुलिम्पति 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 पादुके स्वयं त्वां पादुके स्वयं त्वां पादुके स्वयं त्वां अनुरूपेण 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 पदेन रङ्गनाथः पदेन रङ्गनाथः पदेन रङ्गनाथः। अवधात हिमाम् अवधात हिमाम् अवधात हिमाम् शुकानुषक्तं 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 पदरक्षे त्वयि पदरक्षे त्वयि पदरक्षे त्वयि। रङ्गिणः कदाचित् रङ्गिणः कदाचित् रङ्गिणः कदाचित् किमपि स्थितं किमपि स्थितं किमपि स्थितं अद्वितीयमाल्यम् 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 विरलावस्थित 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 मौक्तिकं स्मरामि मौक्तिकं स्मरामि मौक्तिकं स्मरामि। असहाय गृहीत असहाय गृहीत असहाय गृहीत रङ्गनाथां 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 अवरोधाङ्गणसीम्नि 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 पादुके त्वां पादुके त्वां पादुके त्वां सुदृशस्वयं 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 अर्चयन्ति दूरात् अर्चयन्ति दूरात् अर्चयन्ति दूरात्। अवतंसोत्पल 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 वासितैरपाङ्गैः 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 निर्विश्यमानमपि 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 नूतनसन्निवेशं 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 कैवल्यकल्पितविभूषण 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 कायकान्तिं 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 कालेषु निर्विशसि। कालेषु निर्विशसि। कालेषु निर्विशसि। रङ्गयुवानमेका। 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 शृङ्गारनित्यरसिकम्। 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 मणिपादरक्षे। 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 निद्रायितस्य कमितुः। निद्रायितस्य कमितुः। निद्रायितस्य कमितुः। मणिपादुके त्वम्। मणिपादुके त्वम्। मणिपादुके त्वम्। पर्यङ्किका परिसरम्। पर्यङ्किका परिसरम्। पर्यङ्किका परिसरम्। प्रतिपद्यमाना। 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 श्वासानिलप्रचलितेन। श्वासालिनप्रचलितेन। स्वाचालिनप्रचलितेन। भजस्य भीष्णम्। भजस्य भीक्ष्णम्। भजस्य भीक्ष्णम्। नाभीसरोजरजसा। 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 नवमङ्गरागम्। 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 शतयितवतिरजन्याम्। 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 पादुके रङ्गबन्धौ। पादुके रङ्गबन्धौ। पादुके रङ्गबन्धौ। चरणकमलपार्श्वे। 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 सादरं वर्तसे त्वम्। सादरं वर्तसे त्वम्। सादरं वर्तसे त्वम्। फणिपतिशयनीयात्। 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 उत्थितस्य प्रभाते। उत्थितस्य प्रभाते। उत्थितस्य प्रभाते। प्रथमनयनपातम्। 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 पावनं प्राप्तुकामा। पावनं प्राप्तुकामा। पावनं प्राप्तुकामा। चरणकमलसङ्गात्। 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 रङ्गनाथस्य नित्यम्। रङ्गनाथस्य नित्यम्। रङ्गनाथस्य नित्यम्। निगमपरिमलं त्वम्। निगमपरिमलं त्वम्। निगमपरिमलं त्वम्। पादुके निर्वमन्ति। पादुके निर्वमन्ति। पादुके निर्वमन्ति। नियतमतिशयाना। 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 वर्तसे सावरोधम्। वर्तसे सावरोधम्। वर्तसे सावरोधम्। हृदयमधिवसन्तीम्। हृदयमधिसवन्तीम्। हृदयमधिसवन्तीम्। मालिकां वैजयन्तीम्। मालिकां वैजयन्तीम्। मालिकां वैजयन्तीम्। उपनिषदपलाभिः। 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 नित्यम् उत्तंसयीनम्। नित्यमुत्तंसनीयम्। नित्यमुत्तंसनीयम्। किमपि जलधिकन्या। किमपि जलधिकन्या। किमपि जलधिकन्या। हस्तसंवाहनार्हम्। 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 तव तु चरणरक्षे। तव तु चरणरक्षे। तव तु चरणरक्षे। देवि लीलारविन्दम्। देवि लीलारविन्दम्। देवि लीलारविन्दम्। चरणसरसिजं तत्। चरणसरसिजं तत्। चरणसरसिजं तत्। चारु चाणूरहन्तुः। चारु चाणूरहन्तुः। चारु चाणूरहन्तुः। अखिलान्तः पुरवारेषु। अखिलान्तः पुरवारेषु। अखिलान्तः पुरवारेषु। अनेकवारं पदावनि स्वैरम्। अनेकवारं पदावनि स्वैरम्। अनेकवारं पदावनि स्वैरम्। अनुभवति रङ्गनाथो। अनुभवति रङ्गनाथो। अनुभवति रङ्गनाथो। विहार विक्रान्ति सहचरीं भवतीम्। विहार विक्रान्ति सहचरीं भवतीं। विहार विक्रान्ति सहचरीं भवतीम्। शृङ्गारपद्धतिः मुற்றிற்று. कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।